जय लक्ष्मी माता। भक्तों, आप क्या कर रहे हैं? आप ऐसे ही हाथ पे हाथ रखे बैठे रहेंगे? अभी भी मौका है। जल्दी से इस मंत्र का लाभ उठा लो, नहीं तो असर खत्म हो जाएगा तो आप बहुत पछताएंगे। भक्तों, हिंदू शास्त्र में बहुत अधिक मान्यताएं मिली हैं और यह बहुत ही प्राचीन लक्ष्मी माता का एक ऐसा शक्तिशाली मंत्र है जिसके द्वारा बहुत सारे लाखों करोड़ों भक्तों को अनेकों बड़े बड़े लाभ हुए हैं, जिनके प्रमाण उन भक्तों ने खुद खुद दिए हैं और कहा है कि मैंने इस लक्ष्मी मंत्र से बहुत लाभ उठाए हैं। लेकिन सबसे ज़्यादा यह मंत्र धन की प्राप्ति करवाता है, क्योंकि यह माता लक्ष्मी को शीघ्र प्रसन्न कर देता है। और आप तो जानते ही हैं, माता लक्ष्मी को धन की देवी कहा जाता है। यदि आपने उन्हें प्रसन्न कर दिया तो आपकी तो बल्ले बल्ले है, भाग्य चमक उठेगा। आपकी स्थिति कैसी भी हो, चाहे आप जितने भी गरीब हो, चिंता ना करें। बस माता लक्ष्मी के ऊपर भरोसा करके इस मंत्र को अपने फोन पर 21 बार चलाकर छोड़ दें और इस मंत्र की ध्वनि आपके कानों तक ही सुनाई देनी चाहिए। बस इस बात का ध्यान रखिए और पूरे श्रद्धा और विश्वास के साथ इस मंत्र का श्रवण करिए। तो चलिए भक्तों, बिना देरी किए शुरू करते हैं। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि। ह्रीं क्लीं कमलवासिन्यै नमः।
महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि ह्रीं क्लीं कमलवासिन्यै नमः। महालक्ष्मी धन्यः भवतु मयि कृपां कुरु स्वसन्ततिं तावत् धनिकं धनिकम् अहं भवतः आश्रये अस्मि